मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। किं सूत्रं पाठनीयम्? इदानीं तस्मिन् दिनचर्यां ष्टुनाष्टुः अपि अभूत्। शात् अभवत् इति मन्ये। ष्टुनाष्टुः अपि अभवत् वा? आं सर रामषष्ठः रामष्टीकति इति अभवत् इति मन्ये। अभवद्वा? भवतु तर्हि नपदान्ताट्टोरनाम् इति सूत्रस्य पाठः कर्तव्यः। भवतु। नपदान्ताट्टोरनाम् नपदान्ताट्टोरनां न पदान्तात् टोः अनाम् इति चतुष्पदात्मकं सूत्रं वर्तते। अत्र यद्यपि अत्र नपदान्ताट्टोरनाम् इति यत् सूत्रं वर्तते तत्र अनाम् इति पदान्तात् इत्यस्य विशेषणं वर्तते। पदान्तादित्यस्य अथवा टोः इत्यस्य पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति। तथा च तोः इत्यस्य विशेषणम् अनामिति तोः इति। तोः इत्यस्य विशेषणं भवति चेत् अनाम् इति प्रथमा विभक्तौ वर्तते, तोः इति तु षष्ठी विभक्तौ वर्तते। कथं भिन्नविभक्तिकम् एतत् कथं विशेषणविशेष्यभावः कथं संगच्छते इति प्रश्नः। तत्र वक्ति भोः अत्र अनाम् इति यत् पदं श्रूयते यद्यपि तत्पदं षष्ठी विभक्तौ वर्तते, परन्तु तत्र यदि षष्ठी विभक्तौ भवति चेत् तर्हि अनामः इति वक्तव्यं, परन्तु तत्र अनामः इति नास्ति, अनाम् इति वर्तते। तत् कथं संगच्छते इति प्रश्ने तत्र वक्ति भट्टोजि महोदयः अनाम् इति लुप्तषष्ठीकं पदम् इति। अनाम् इति यद्यपि अत्र अनामः इत्येव वर्तते, परन्तु तत्र षष्ट्याः सोः लुकालुप्तत्वात् षष्ठीविभक्तेः तत्र षष्ठीश्रवणं न भवति, अपि तु सा विभक्तिः षष्ठीविभक्तिः एव इति मन्तव्यम्। एवं तथा च सूत्रार्थः एवं सम्भवति। इदानीं पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति। तथा च तस्य उदाहरणं भवति षट् सन्तः इति। षट् सन्तः, षट् सन्तः इत्यत्र षट् इत्यत्र टवर्गः वर्तते, अनन्तरं सकारः वर्तते। तथा च पूर्वसूत्रेण ष्टुनाष्टुः इति सूत्रेण अत्र ष्टुत्वस्य प्रसक्तिः वर्तते। स्तोः ष्टुनायोगे ष्टुः स्यात् इत्युक्तत्वात्। तथा च अत्र सकार तवर्गस्य सत्वात् टवर्गयोगस्यापि सत्वात् अत्र सकारस्य षत्वं स्यात् इत्यापत्तिः, परन्तु अनेन सूत्रेण निषेधः क्रियते इति कृत्वा अत्र सन्धिः न भवति, ष्टुत्वं न भवति इत्यभिप्रायः। तर्हि किं भवति? षट् सन्तः इत्येव तिष्ठति। एवं षट् ते इत्यस्ति। षट् ते इत्यत्रापि षट् इत्यत्र टवर्गः वर्तते, ते इत्यत्र तवर्गः वर्तते, तालव्यतवर्गः। तथा च तादृश इचुयशानां तालव्यनः दान्त्य दन्ततवर्गः वर्तते। तथा च तत्रापि यद्यपि पूर्वसूत्रेण ष्टुत्वं स्यात्, परन्तु अनेन सूत्रेण निषेधः कृतः, अतः न भवति, षट् ते इत्येव तिष्ठति इत्यभिप्रायः। एवम् अत्र दलकृत्यचिन्तनं करोति। पदान्तात् इति किम् इति। पदान्तात् किम्?
बहु सूत्रे न पदान्ताट्टोरणाम् इति सूत्रे पदान्तादित्युक्तवान्। किमर्थं पदान्तादिति वक्ति भवान्? मास्तु, पदान्तादिति मास्तु। तर्हि सूत्रार्थः कथं स्यात्? टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति सूत्रार्थः स्यात्। अर्थात् टवर्गात् परे यदि सकार तवर्गौ स्तः तदा ष्टुत्वं न भवति। एवं सति ईड् ते इत्यस्ति, ईट् इत्यस्ति, ईट् इत्यत्र ते इति तिङ् प्रत्ययः, तथा च ईट् इत्यत्र विद्यमान टकारस्य जलां जशोन्ते इति सूत्रेण डत्वं भवति, तथा च ईड् ते इति, ईड् ते इत्यवस्थायां तत्र ईट्टे इति ष्टुत्वम् अपेक्षितं, परन्तु इदानीं निषेधः कृतः वर्तते इति कृत्वा अत्रापि ष्टुत्वं न स्यात्, अनिष्टं रूपं सञ्जायेत। तन्मा भूदित्येतदर्थं पदान्तात् इति पदस्य ग्रहणं कृतम्। इदानीं सूत्रार्थः पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति सूत्रार्थः सम्पद्यते। तथा च ईड् ते इत्यवस्थायां ते इति यः तिङ् प्रत्ययः परे वर्तते तदा ईट् इति एकदेशे विद्यमान ईट् इत्यस्य पदसंज्ञं नास्ति। सम्पूर्णस्य अर्थात् ईट्टे इति सम्पूर्णस्य पदसंज्ञं वर्तते, न तु ईड् इत्यत्र ईट्टे इत्यत्र पदैकदेशे विद्यमान ईड् इत्यस्य नास्ति पदसंज्ञं। तथा च पदसंज्ञायाः अभावात् तत्र पदान्तात् टवर्गात् यदि भवति सकारतवर्गः तदा एव निषेधः, परन्तु पदान्तात् टवर्गान्नास्ति अत्र, तथा च तत्र निषेधः न भवति। निषेध अभावे तत्र ष्टुत्वं भवति इति कृत्वा ईट्टे इति रूपम् इष्टं रूपं सम्भवति इति। तदर्थं पदान्तादिति आवश्यकम्। एवमेव टोः इत्युक्तवान्। टोः टवर्गात् इति, टवर्गात् परस्य इति। टवर्गादिति किमर्थं? कुतः इत्युक्ते पूर्वसूत्रे तावत् ष्टुनाष्टुः इत्यत्र ष्टुनाष्टुः इति सूत्रे तावत् शकारटवर्गयोः योगे तावत् शकारटवर्गौ स्तः इति, तथा च तत्र शकारस्यापि सङ्ग्रहः कृतः वर्तते। शकारसङ्ग्रहः पूर्वसूत्रेणैव अनुवृत्तिं कृत्वा अत्रापि ष्टोः इति वक्तुं शक्यते। तथा च किमर्थं केवलं नपदान्तात् टोः इति टवर्गस्य अत्र अनुवादं कृत्वा किमर्थं अत्र एवं निषेधः कृतः वर्तते इति प्रश्ने तत्र वक्ति भोः, यदि टवर्गादिति न वदामः तर्हि शकारोऽपि पूर्वसूत्राद् अनुवृत्तिः स्यात्, शकारस्यापि, अर्थात् ष्टुः इत्यत्र विद्यमान शकारटवर्गौ अनुवर्ततः। एवं उभावपि यदि अनुवर्ततः अनुवर्तेते तदा किं भवति इत्युक्ते तदा सर्पिष् तमम् इत्यस्ति। सर्पिष् तमम् इत्यत्र सर्पिष् इत्यत्र शकारः विद्यते, सर्पिष् तमम् इति। तथा च तत्रापि किं स्यात्? अयं निषेधः स्यात्, अर्थात् अत्र ष्टुत्वं भवति, सर्पिष्टमम् इति भवति, परन्तु टोः इति न वदति, अपि तु ष्टोः इति वदति चेत् तदा शकारात् तवर्गयोगे अपि तवर्गस्य शकारयोगे अपि ष्टुत्वं न स्यात् इत्यापत्तिः। तथा च तत्र सर्पिष् तमम् इत्यत्र तवर्गस्य ष्टुत्वं न स्यात्, सर्पिष् तमम् इत्येव अनिष्टं रूपं सञ्जायेत। तन्मा भूत् इत्येतदर्थम् अयं कथयति टोः इति अत्र सूत्रे। तथा च इदानीं पूर्वसूत्रात् शकारस्य अनुवृत्तिः न भवति, केवलम् अत्र टोः इति उक्तत्वात्, टवर्गात् परस्य इति उक्तत्वात् अत्र टवर्गात् परे यदि सकारतवर्गः भवति चेत् तदा एव निषेधः। तथा च अत्र
टवर्गात् परे नास्ति, शकारात् परे विद्यते, अतः अत्र अष्टुत्वनिषेधः न भवति, अपि तु सर्पिष्टमम् इति रूपं सिद्ध्यति इत्यभिप्रायः। एवमेव तत्र सूत्रे अनामः इति, अर्थात् अनामः नाम नाम भिन्नम् इति। ष्टुत्वनिषेधः यदि सकारतवर्गयोः ष्टुत्वनिषेधः भवति, कस्य इत्युक्ते नाम इति शब्दं त्यक्त्वा, नाम इति पदं त्यक्त्वा अन्येषां तवर्गाणां सकारतवर्गाणां सत्त्वे तदा एव निषेधः भवति। परन्तु नाम इति पदसत्त्वे तावत् तत्र निषेधः न भवति इति। तत्र किञ्चित् अर्थात् ईषदिव विपरिणामं करोति वार्तिककारः। भोः तत्र सूत्रे अनाम इति उक्तवान्, अनाम इति अनाम इत्यस्ति, परन्तु केवलं नामशब्दसत्त्वे ष्टुत्वं भवति इति न वक्तव्यं, नवति नगरी इत्यादि शब्दानाम्, अर्थात् अत्र सूत्रस्य अयम् अभिप्रायः नपदान्तात् टोरनाम् इति न सूत्रं, नपदान्तात् टोः टोरनां नवति नगरीणाम् इति सूत्रं, तस्य अभिप्रायः वार्तिककारस्य। तथा च इदानीं षट् नाम इत्यवस्थायां षट् इत्यत्र जष्ट्वं भवति चेत् षड् इति, नाम इत्यवस्थायाम् अनेन सूत्रेण निषेधे प्राप्ते अनाम इति निषेधस्य सत्वात् नाम भिन्नस्य इत्युक्तत्वात् तत्र ष्टुत्वं भवति, तथा च षण्णाम इति रूपं भवति। एवमेव षट् नवतिः इति, तत्रापि षण्णवतिः इति रूपं भवति। षट् नगर्यः, तत्रापि षण्नगर्यः इति रूपं संजायते इत्यभिप्रायः। अनन्तरं सूत्रं वर्तते तोः षि इति। तोः षि इति द्विपदात्मकं सूत्रं वर्तते। तोः इति षष्ठी, षि इति सप्तमी, तथा च तवर्गस्य शकारे परे नष्टुत्वम् इति वक्ति। नष्टुत्वं तवर्गस्य शकारे परे नष्टुत्वम् इति। तथा च नपदान्तादिति सूत्रात् न इत्यनुवर्तते। तथा च किं भवति, अत्र ष्टुत्वं न भवति इत्यभिप्रायः। ष्टुत्वं न भवति चेत् तस्य उदाहरणं भवति सन् षष्ठः। यद्यपि सन् षष्ठः इत्यवस्थायां सकारतवर्गयोः शकारचवर्गाभ्यां योगे तत्र शकारटवर्गाभ्यां योगे ष्टुत्वं स्यादिति, परन्तु अत्र ष्टुत्वं न भवति इत्युक्तवन्तः। अतः सन् षष्ठः इत्येव तिष्ठति। तत्र नकारस्य नकारः न भवति, टवर्गीयनकारः अर्थात् मूर्धन्यनकारः न भवति इत्यभिप्रायः। एवं जलां जशोन्ते इति सूत्रं। जलां जशोन्ते इति, जलां जशोन्ते इति सूत्रस्य इदं सूत्रं पूर्वमेव पाठितं। कुत इत्युक्ते कुत्र तत्र पठत् पठत् इति आगतं खलु दृष्टान्तः, पठत् पठदिति इत्यादि। तत्र पठत् पठदिति इत्यत्र पठत् इत्यस्य तकारस्य दकारः आगतः। कथम् इत्युक्ते जलां जशोन्ते इति सूत्रेण इति पूर्वमेव उक्तम्। अथापि हल् सन्धिप्रकरणमिदम् इत्युक्त्वा इति अत्र हल् सन्धिप्रकरणे अपि अस्य सूत्रस्य परिगणनं कर्तव्यम्। अतः अत्रापि वक्ति जलां जशोन्ते इति। वाक् ईशः, जल्वर्णानां जश्वर्णाः भवन्ति अन्ते इति। तथा च जल्वर्णानां जश्वर्णः भवति इत्युक्तत्वात् अत्र किं भवति, वाक् ईशः इत्यत्र झल्वर्णः नाम वाक् इति ककारः, तस्य जश्वर्णः नाम स्थानि अर्थात् स्थानसाम्यात् जश्वर्णः नाम जबगडद, जबगडद इत्यत्र गकारः भवति। अतः वाग् ईशः वागीशः इति। एवमेव चिद्रूपं, चित् रूपम् इत्यस्ति। चित् इत्यत्र तवर्गः तकारः, तकारस्य जश्वर्णः नाम
जबगडद इत्युक्तत्वात् दकारः स्थानिना अर्थात् स्थानसाम्यात् दकारः आगच्छति तदा चिद्रूपम् इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अनन्तरं सूत्रं वर्तते यरोनुनासिके अनुनासिको वा इति। यरोनुनासिके अनुनासिकः वा, यरः अनुनासिके अनुनासिकः वा इति चतुष्पदात्मकं सूत्रं वर्तते। भवतु श्वः किञ्चित् अधिकं कुर्मः, अद्य किञ्चित् कार्यान्तरं वर्तते मम, अतः श्वः कुर्मः भवतु। व्यासाय भवनाथाय शेषाय गुणराशये सत्याय शुद्धविद्यामृताय च नमो नमः। तपस्वाध्याय कृष्णपूजार्थं विशेषं हरे नमः।